अथ श्री विष्णु सहस्रनाम स्तोत्रम् अथ ध्यानम् शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। ओम विष्णवे नमः। नमस्कारान् समर्पयामि। ओम श्री परमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभो विष्णवे नमः। समस्त भूतानां आदिभूताय बुभ्रुते अनेक रूप रूपाय विष्णवे प्रभो विष्णवे। वैशंपायन उवाच श्रुत्वा धर्मनशेषेण पावनानि च सर्वशः युधिष्ठिर सन्तनवं पुनरेवाभिभाषत। युधिष्ठिर उवाच किमेकं देवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्त प्राप्नुर्युर्मानवः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततो स्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखहातिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नर्हसदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलं देवतं देवतानं च भूतानां यो व्ययः पिता। अतः सर्वाणि भूतानि भवत्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेवायुगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापा भयापहं यानि नामानि गौराणि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतले। ओं विश्वं विष्णुर्वषट्कारो भूतभव्यभवप्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदाम्नेता प्रधानः पुरुषेश्वरः नारसिंह बभूः श्रीमान् केशवः पुरुषोत्तमः सर्व सर्व शिवस्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्पराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुष्ट्वष्टा स्थविष्ठः स्थविरुद्ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनवी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्युतः वृषाकपेयमेयात्मा सर्वयोगविनिःसृतः।
वसुर्वशु मनः सत्य समात्मा सम्मितः समः अमोध पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः श्रुतिस्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनोर्जनार्दनः वेदो वेद विद्व्यंगो वेदांगो वेदविद् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टा चतुर्भुजः भ्राजिष्णं भोजनं भोक्ता सहिष्णुर्जगदादिजः अनदो विजयो जेता विश्वयोनिः पुनर्वशुः उपेन्द्रो वामनः प्रांशु रमोदः सुचिरर्जितः अतीन्द्रियः संग्रह सर्गो ऋतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधिकृत् महेश्वासो महिर्भर्ता श्रीनिवासः शतां गतिः अनिरुद्ध सुरानंदो गोविंदो गोविदांपतिः मरिचिर्द मनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्षिंः संधाता संधिमान् स्थिरः अजो दुर्मर्षणः शान्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषास्त्रग्भिः वाचस्पतिरुदारधिः अग्राणी ग्रामिणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृता संप्रतर्दनः असंवर्तको वह्नी रणीलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वद्रुग् विश्वभुग्विभुः सत्कर्ता सत्कृता साधुर्हन्योनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकुच्छुचिः सिद्धार्थ सिद्धिसंकल्प सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपरवा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दुर्धुरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिवभीष्टप्रकाशनः ओजस्ते ज्योतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां शुद्भास्करद्युतिः अमृतां शुद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादि कृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रदितः प्राणः प्राणदो वाशवानुज अपां निधि हृदिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तार शूरः शौरिजनेश्वरः अनुकूल सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत् महर्धि वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितोर्मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः
संस्थानस्थानदुध्रुवः परद्धि परमस्पष्टतुष्टपुष्टसुभेक्षणः रामो विराम विरजो मार्गो नेयुनयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठ पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरजोक्षजः ऋतुसुदर्शन काला परमेष्ठी परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोनर्थो महाकोशो महाभोगो महाधनः अनिर्वरणास्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रेमीरनक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो मेद्यश्च क्रतुशत्रं शतांगतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुदोषः सुखदः सुहद् मनोहरोजित क्रोधो वीरबाहू विदारणः स्वापनः स्वापनो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् विज्ञाता सहस्रांशूर् विधाता कृतिलक्षणः गवस्ती नेमिः सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभूत् गुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृभुक्ता कपीन्द्रो भुरिदक्षिणः सोमपो मृतपः सोम पुरुजित् पुरुषोत्तमः विनयो जय सत्यसङ्गो दासाह्य शाश्वताम्पतिः जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्भो निधि रनन्तात्मा महोदधीशयोऽन्तकः अजो महाह्यस्वाभाव्यो चितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनोपतिः श्रीपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदिः गुह्यो गभीरगहनो गुप्तश्चक्रगदाधरः वेद्यः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवि स्पृसर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिषामासामगः साम निर्वाणं भेषजं विसक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभक्षो वृषप्रियः अनिवर्ति निवृतात्मा संक्षिप्ता क्षेमकुच्छिवः श्रीवक्षः श्रीवासः श्रीपति श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयश्रयः स्वक्षस्वङ्गसदानन्दो नन्दर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्णः सर्वतच्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूषिर्विशोकः शोकनाशनः अर्चिष्मानञ्चितः कुम्भो विशुधात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्यो मितविक्रमः कालनेमी निहावीरः सौवरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म
ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तु महायज्वा महायज्ञो महाहविः स्तव्य स्तव प्रिय स्तोत्रं स्तुतिः स्तोतारण प्रियः पुण्यः पुरीता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वशुमनाहविः षद्गति षत्कृति षत्ता सद्भूतिः षत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दित्यमूर्तिर्नमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकः सः कः किं यत्तत्पदनमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमशून्यो धृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजोधन्य सप्तमेधाधराधरः तेजो वृषो धृतिधर सर्वशत्रुभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुर्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुर्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नलाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविज्ञयी सुवर्णबिन्दुरक्षभ्यः सर्ववागीश्वरेश्वरः महारदो महागर्तो महाभूतो महानदिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रधो दुम्बरो स्वस्थश्चारुणाधनशूदनः सहस्रार्चिशक्तजिह्वः सप्तैधः सप्तवाहनः मूर्तिरनदोचिन्तो भयकृद्भयनाशनः अणुमृहस्कृशः स्थूलो गुणभृण्यगुणो महान् अद्रुतः स्वद्रुतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमः श्रवणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितादमः अपराजितः सर्वशो नियन्ता नियमोऽयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहुर्यः प्रियकृत् प्रियवर्धनः विहाय सगतिर्ज्योति सुरुचित् भूतभुग्विभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो हूतभुभोक्ता सुपदो नैकजोग्रजः अनिर्वर्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत्स्वस्ति स्वस्तिभृत्स्वस्तिदक्षिणः अरौद्रः कुण्डलीचक्रे विक्रम्युर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वित्तभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनापर्वतस्थितः अनन्तो रूपोऽनन्तस्त्रीर्जितमृत्युर्भयापहः चतुरस्त्रोगवीरात्मा विदिशो व्यादिशो दिशः अनादिभुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वं विधेयात्मा
जन्म मृत्यु जरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रतितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञकृद्यग्नि यज्ञभृग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टः क्षितिशः पापनाशनः शङ्खवृन्दनकीचक्री सर्गधनवागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रणहलायुधः ॐ नमः इति नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादा शिशिरोर्बाह्वये सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणी नमः ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यमानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यशास्त्रनाम स्तोत्रं सम्पूर्णं कृष्णार्पणमस्तु। जय द्वारिकाधीश।